सरलभाषा संस्कृतं सरसभाषा संस्कृतं सरससरलमनोज्ञमङ्गल देवभाषा संस्कृतम्। नमो नमः। अहं मधुलिका षष्ठ्याः कक्षायाः द्वितीयं पाठं पाठयितुम् उपस्थिता भवतां पुरतः। शीर्षकः च आकारान्त स्त्रीलिङ्गः। ह्यः वयं सर्वे प्रथमे पाठे किं पठितवन्तः? अकारान्त पुल्लिङ्गशब्दाः यथा बालकः, सौचिकः, वृद्धः इत्यादयः। तेषां कृते प्रयुज्यन्ते स्म पुल्लिङ्गसर्वनामशब्दाः के? एषः, एतौ, एते निकटार्थे। दूरार्थे सः, तौ, ते। प्रश्नाय कः, कौ, के। त्रिषु वचनेषु। अर्थात् प्रथम पाठे पुल्लिङ्गसर्वनामशब्दाः वयं पठितवन्तौ। दूरार्थे सः, तौ, ते। निकटार्थे एषः, एतौ, एते। प्रश्नाय कः, कौ, के। अद्य वयं सर्वे पठिष्यामः स्त्रीलिङ्गशब्दाः, तेषां कृते प्रयुज्यमानाः सर्वनामशब्दाः अपि। निकटार्थे एषा, एते, एताः। दूरार्थे सा, ते, ताः। प्रश्नाय का, के, काः। किन्तु पूर्वं वदन्तु सर्वे स्त्रीलिङ्गशब्दाः का? स्त्रीलिङ्गः अर्थात् संस्कृते त्रयः लिङ्गाः भवन्ति। पुल्लिङ्गः, स्त्रीलिङ्गः, नपुंसकलिङ्गः च। स्त्रीवाचकाः शब्दाः स्त्रीलिङ्गशब्दाः कथ्यन्ते। यथा घटिका, बालिका, लता, चटका, दोला, महिला इत्यादयः। अत्र पश्यन्तु बालिका। अन्ते कः वर्णः अस्ति? वर्णविच्छेदः यः पठितवन्तः नु। ब आकार, ल इकार, क आकार। बालिका। अन्ते कः? आ वर्णः। चटका। अन्तिमः वर्णः कः? च हलन्त अ अकार, ट हलन्त अकार, क हलन्त आकार। पुनः अन्ते कः? आ आकारः। दोला। त हलन्त ओ, ल हलन्त आ। अन्तिमः वर्णः कः? आ। अर्थात् सर्वत्र आ इति वर्णाः सन्ति। एते सर्वे एव आकारान्तशब्दाः सन्ति। सर्वे आकारान्तशब्दाः सर्वदा स्त्रीलिङ्गे भवन्ति। स्पष्टमस्ति नु? ईकारान्तः अपि भवति, किन्तु अत्र वयं सर्वे किं पठिष्यामः? आकारान्त स्त्रीलिङ्गशब्दाः। यथा माला, नौका, अन्य मक्षिका अर्थात् मक्खी, चटका अर्थात् गौरैया, कुञ्चिका, धाविका, महिला, पिपीलिका। पिपीलिका जानन्ति सर्वे? चीटी। पिपीलिका, मापिका, छुरिका, अध्यापिका इत्यादयः। अत्र पश्यन्तु आकारान्त स्त्रीलिङ्गशब्देषु अन्ते कः वर्णः भवति? आ। ध्यातव्यः अस्ति एतत्। अन्ते कः वर्णः? आ। अतः एतेषां शब्दानां कृते, ये आकारान्त स्त्रीलिङ्गशब्दाः सन्ति, एतेषां कृते सर्वनामशब्दाः प्रयुज्यन्ते। निकटार्थे एषा, एते, एताः। दूरार्थे सा, ते, ताः। प्रश्नाय का, के, काः। इदानीम् अहं प्रश्नं करोमि, अर्थात् का इति शब्दः भवितुं शक्यते। उत्तरमपि किं भविष्यति? आकारान्त स्त्रीलिङ्गशब्दः भविष्यति। ध्यानेन पश्यन्तु, ध्यानेन उत्तरन्तु च। का यानं चालयति?
चालिका लेडी ड्रैवर् चालिकायानं चालयति। का गच्छति? बालिका बालिका गच्छति। का विहरति? चटका चटका विहरति। सर्वदा का इत्यस्य उत्तरं किं जायते? स्त्रीलिङ्गशब्दः एव, संज्ञाशब्दः। पुनश्च एकवचने किं भवन्तः सर्वे एव अपश्यन्? एकवचने संज्ञाशब्दे आ आगच्छति अन्तिमे वर्णः। क्रियापदेषु अन्तिमः वर्णः किम् अस्ति? ति। बालिका गच्छति, पश्यन्तु ध्यानेन। चालिका यानं चालयति, क्रियापदेषु किमस्ति? ति। एकवचने यदि स्त्रीलिङ्गशब्दः अस्ति अथवा पुल्लिङ्गशब्दः ति। चटका विहरति, बालिका चालिका चटका सर्वत्र अन्तिमपदकः आ, अन्तिमवर्णकः आ। क्रियापदेषु अन्तिमवर्णकः ति। गच्छति, चालयति, विहरति। स्पष्टमस्ति? यानी संज्ञा शब्द आकारांत यदि हम बोल रहे हैं तो अंतिम में क्या है? आ है, और क्रियापद में अंतिम वर्ण क्या है? ति है। तो ध्यान से सोचिए, एक वचन में हम जहाँ भी बोल रहे हैं तो संज्ञा के साथ, कर्ता के साथ जो क्रिया है वह एक वचन में ति लग रहा है। स्पष्ट है ना? इदानीं द्विवचने चटका चटका चटके, बालिका बालिका बालिके द्विवचनमस्ति। यदि द्वे बालिके तर्हि बालिके, बालिका बालिका बालिके। तथैव उसी तरह छुरिके, धाविके, शिक्षिके, घटिके, दोले, लते। अर्थात एक वचने अंतिमः वर्णः का आसीत्? कः आसीत्? आ। द्विवचने अंतिमः वर्णः कः? ए। स्पष्टमस्ति? आकारान्त स्त्रीलिङ्गशब्देषु प्रथमा विभक्तौ द्विवचने किम् आगच्छति? ए। बालिका बालिके, चटका चटके, अजा अजे, गीता गीते, शिक्षिका शिक्षिके, दोला दोले। अत्र प्रश्नवाचकमपि किं भविष्यति? के धावतः? धाविके धावतः। के गच्छतः? बालिके गच्छतः। के विहरतः? चटके चटके विहरतः। के चरतः? अजे अजे चरतः। अत्र इदानीं बहुवचनं पश्यन्तु। अजा एका अजा, पुनः एका अजा, पुनः एका अजा, पुनः अन्याः अपि भवितुं शक्यन्ते। अजा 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 मिलित्वा अजाः। स्थालिका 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 स्थालिकाः। बहुवचने किं भवति? आः। आ इत्यस्य वर्णस्य परिवर्तनं किं जायते? आः। अनेन एव चटकाः, घटिकाः, दोलाः, लताः, छुरिकाः, धाविकाः, शिक्षिका शिक्षिकाः, गायिका गायिकाः। स्पष्टमस्ति? इदानीम् अन्यं ध्यानेन पश्यन्तु। प्रथम एकवचने प्रथमा विभक्तौ किम् आसीत्? आ। अन्तिमः वर्णः आ। बहुवचने कः? आः। बहुवचने किम् आगच्छति? आः। अनेन प्रकारेण पश्यन्तु, प्रश्नवाचके किं भविष्यति? काः। का के काः। काः सन्ति? स्थालिकाः सन्ति।
काः चरन्ति? अजाः चरन्ति। काः गायन्ति? गायिकाः गायन्ति। काः सन्ति? मालाः सन्ति। काः गच्छन्ति? पिपीलिकाः गच्छन्ति। अनेन प्रकारेण ध्यानेन पश्यन्तु। बहुवचनवाक्येषु अन्तिमः वर्णः कः कः अस्ति? संज्ञापदेषु क्रियापदेषु च ध्यानेन पश्यन्तु। संज्ञापदेषु अन्तिमः वर्णः आह। क्रियापदेषु अन्तिमः वर्णः अन्ति। आह अन्ति। एकवचने कः आसीत्? किं किम् आसीत्? आति। द्विवचने एतः। बहुवचने आह अन्ति। चटकाः विहरन्ति। स्थालिकाः सन्ति। अजाः चरन्ति। गायिकाः गायन्ति। मालाः सन्ति। पश्यन्तु, बहुवचने संज्ञापदेषु आह सन्ति। अन्तिमः वर्णः आह। चटकाः, स्थालिकाः, अजाः, गायिकाः, मालाः। क्रियापदेषु अन्तिमः अन्ति। विहरन्ति, सन्ति, चरन्ति, गायन्ति इत्यादयः। स्पष्टमस्ति? इदानीं ध्यानेन पश्यन्तु। अनेन प्रकारेण आकारान्त स्त्रीलिङ्गशब्दस्य एकवचने, द्विवचने, बहुवचने च कीदृशः रूपः जायते? शब्दरूपः। दोला, दोले, दोलाः। अजा, अजे, अजाः। अन्तिमं वर्णं ध्यानेन पश्यन्तु। आ, ए, आः। महिला, महिले, महिलाः। चालिका, चालिके, चालिकाः। घटिका, घटिके, घटिकाः। स्पष्ट है? संज्ञा शब्दों में अंतिम वर्ण एक वचन में आ, द्विवचन में ए और बहुवचन में आ हो जाता है। तो ध्यान से आप देख रहे हैं, समझ में आ रहा है? अब ध्यान से देखिए क्रियापदों में क्या होता है। क्रियापदों में पुल्लिंग में आपने देखा था अस्ति, एक वचन में था, द्विवचन में अस्तः, बहुवचन में सन्ति। गच्छति, गच्छतः, गच्छन्ति। स्त्रीलिंग में भी अस्ति, स्तः, सन्ति। गच्छति, गच्छतः, गच्छन्ति। अनेन प्रकारेण क्रियापदानां लिङ्गानुसारं परिवर्तनं न भवति, समानानि सन्ति। संस्कृते सर्वदा क्रियापदेषु लिङ्गानुसारं कापि भिन्नता न जायते। हिंदी भाषायां भवति। दौड़ता है, दौड़ती है, दौड़ते हैं, किंतु क्रियापदेषु वचनानुसारं तो परिवर्तनं भवति। दौड़ते हैं किंतु दौड़ता है, दौड़ती है। पुल्लिंगे अपि भविष्यति धावति, स्त्रीलिंगे अपि भविष्यति धावति। क्रियापदेषु कापि भिन्नता न भवति। क्रिया शब्दों में जो विभक्ति लगती है, जो लकार का चिन्ह लगता है, जो क्रियापद बनता है, वह पुल्लिंग में और स्त्रीलिंग में दोनों में समान तरह से चलता है। स्पष्ट है? अब ध्यान से देख लीजिए। एक वचन में क्या था? बालिका के साथ जैसे अस्ति, विहरति। आ है तो क्रिया में क्या लगा रहे हैं हम? ति। बालिके है तो तः, स्तः, विहरतः। बालिका है तो सन्ति, विहरन्ति। अनेन प्रकारेण वाक्यं किं भवति? बालिका अस्ति, द्विवचने बालिके अस्तः, बहुवचने किं भवति? बालिकाः सन्ति। तथैव बालिका विहरति, बालिके विहरतः, बालिकाः विहरन्ति। यदि परीक्षायाम् आगमिष्यति, भवन्तः सर्वे वचनपरिवर्तनं कुर्वन्तु, तर्हि क्रियापदेन सह कर्तृपदस्य अपि परिवर्तनं भविष्यति। कर्ता क्रिया समानरूपेण परस्परं निर्भरं भवति कर्तृवाच्ये। सामान्यवाक्येषु भवन्तः सर्वे एव उभयोः परिवर्तनं करिष्यन्ति। स्पष्टमस्ति नु? इदानीं वदन्तु, एषा का? एषा
दोला एषा निकटार्थे भवति। स्पष्टमस्ति नु? यदि कोऽपि वस्तु समीपे वर्तते तर्हि सर्वनामशब्दः स्त्रीलिङ्गाय किं भवति? एषा। प्रश्नवाचकं किमस्ति? का। शब्दः का अस्ति? दोला। स्त्रीलिङ्ग एकवचनस्य अस्ति नु, अतः शब्दः अपि एकवचने अस्ति एषा, प्रश्नवाचकः अपि का। तथैव पश्यन्तु, एषा माला, एषा चटका, एषा का? एषा बालिका, एषा का? घटिका, एषा महिला, एषा अजा। तथैव स्पष्टाः सन्ति सर्वे एव। इदानीम् अग्रे पश्यन्तु, द्विवचनरूपम्। एषा बालिका, एषा दोला, एषा चटका। इदानीं द्विवचने किं भविष्यति वदन्तु? एषा बालिका द्विवचने एते बालिके, एषा दोला एते दोले। तर्हि प्रश्नवाचकस्य अपि परिवर्तनं भविष्यति, क्रियापदेषु अपि ति-स्थाने तः आगमिष्यति। एते के स्तः? एते दोले स्तः। एते समीपार्थे आकारान्त स्त्रीलिङ्ग शब्दमस्ति दोले, तर्हि प्रश्नवाचकम् अपि भविष्यति के द्विवचने। अर्थात् वचनानुसारम् एव संज्ञापदाय यदि वयं सर्वनामपदं प्रयुज्यामः तर्हि वचनानुसारम् एव भविष्यति। स्पष्टमस्ति? संज्ञा शब्द जो भी होगा, जिस वचन में होगा, उसी वचन में हम सर्वनाम शब्दों का भी प्रयोग करेंगे और उसी के अनुसार क्रियापदों का प्रयोग करेंगे। अब इसी तरह से देख लीजिए, द्विवचन के सारे प्रयोग हैं। एते के, एते माले, एते बालिके, एते चटके, एते के घटिके, एते के महिले, एते अजे, एते पिपीली के, 2 चीटियाँ, एते लते। इदानीं बहुवचनम्। एषा एते बहुवचने किं भवति अस्मा? एताः। एताः काः सन्ति? एताः दोलाः सन्ति। दोला अर्थात् झूला, झूला सन्ति। एताः दोलाः सन्ति। समीपार्थे बहुवचने सर्वनाम शब्दं किं भवति? एताः। संज्ञाशब्दः कः अस्ति? दोलाः। तथैव सर्वनाम शब्दः कः? एताः। तस्यै प्रश्नवाचकः कः? दोलायै काः? दोलाः अस्ति नु बहुवचने, अतः प्रश्नवाचकम् अपि बहुवचने अस्ति काः। इदानीं भवन्तः अनेन प्रकारेण एव अन्यानि उदाहरणानि पश्यन्तु। एताः मालाः, एताः का? एताः बालिकाः, एताः महिलाः, एताः अजाः। अनेन प्रकारेण एव ध्यानपूर्वकं पुनः पश्यन्तु। एकवचने का आसीत्? एषा का अस्ति? एषा दोला अस्ति। द्विवचने एते के स्तः? एते दोले स्तः। बहुवचने एताः काः सन्ति? एताः दोलाः सन्ति। ध्यानेन पश्यन्तु। एषा एते एताः, का के काः, दोला दोले दोलाः, अस्ति स्तः सन्ति। सर्वत्र वचनानुसारं परिवर्तनं जायते। सब जगह वचन के अनुसार परिवर्तन हो रहा है। ध्यान से देख लीजिए। हमने दूर के लिए इसके स्थान में यहाँ पर अभी तक हमने क्या पढ़ा? नज़दीक के लिए। अब स्त्रीलिंग आकारांत शब्दों के लिए, संज्ञा शब्दों के लिए, दूर के लिए हम क्या प्रयोग करेंगे, इसे देखते हैं। ईशा के स्थान में क्या हो जाएगा? ए वर्ण हटा देंगे, केवल शब्द रूप आपने पूरा पढ़ा है पहले जो, वही रहेगा।
एषा एते एताः था, अभी क्या हो जाएगा? सा ते ताः। प्रश्नवाचक का के का। स्पष्ट है? ध्यान से देख लीजिए। दूर के लिए वही प्रश्न है। उसी तरह से सा का अस्ति, सा अजा अस्ति। सा का अस्ति, सा घटिका अस्ति। द्विवचने ते के अस्तः, ते अजे अस्तः। ताः काः सन्ति? बहुवचने पश्यन्तु, ताः अजाः सन्ति। पुनः एकवचने एषा का नदी, का प्रश्नवाचकः अस्ति। एषा गङ्गा नदी, गङ्गा। एतस्मै शब्दाय आगतः वर्तते का। का गायिका, एषा गायिका। के पुष्पमाले, ते पुष्पमाले। काः क्रीडन्ति, बालिकाः क्रीडन्ति। एकवचनं, द्विवचनं, बहुवचनं सर्वे एव अवगताः नु? इदानीम् एकवारं पुनः पश्यन्तु सर्वे। पुल्लिङ्गे सर्वनाम शब्दाः के आसन्? एषः, एतौ, एते। पुनः दूरार्थे सः, तौ, ते। प्रश्नवाचके कः, कौ, के। स्त्रीलिंग सर्वनाम शब्दानि ध्यानपूर्वकं पश्यन्तु। स्त्रीलिंग सर्वनाम शब्दान् निकटार्थे एषा, एते, एताः। दूरार्थे सा, ते, ताः। प्रश्नवाचकाय का, के, काः। ध्यानेन पश्यन्तु। एते, ते, के पुल्लिङ्गे अपि वर्तते, स्त्रीलिङ्गे अपि वर्तते, किन्तु अर्थभेदः अत्र वर्तते। ईशा, एते, एताः, सा, ते, ताः, का, के, काः स्त्रीलिङ्गशब्दाय वर्तते नु। क्रियापदानि सन्ति, अस्ति, स्तः, सन्ति। पुल्लिङ्गस्थाने अपि भवति एते, ते, के। अर्थभेदः वर्तते नु। कः अर्थभेदः अस्ति? इदानीम् एतानि वाक्यानि ध्यानेन पश्यन्तु, अवगच्छन्तु च कः अर्थभेदः। एते के, एते पुरुषाः, पुरुषः, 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 बहवः पुरुषाः। एते के, एते पुरुषाः। एते के, एते महिले, महिला, महिला, महिले। ते के, ते पुरुषाः, पुरुषः, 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 पुरुषाः। ते के, ते महिले, महिला, महिला। अर्थभेदः अस्ति नु। कः अर्थभेदः? पुल्लिङ्गे बहुवचनाय प्रयुज्यते एते अथवा ते अथवा के, किन्तु स्त्रीलिङ्गे द्विवचनाय प्रयुज्यते ते, एते, के वा। स्पष्टमस्ति नु? इदानीं पर्यन्तं किं किं पठितवन्तः भवन्तः सर्वे? आकारान्त स्त्रीलिङ्गशब्दाः यथा दोला, घटिका, चटका, वीणा इत्यादयः। तेषां कृते सर्वनामपदानि सा, ते, ताः, एषा, एते, एताः, का, के, काः। तेषां वर्णसंयोजनं कथं भवति एतत् अपि सर्वे एव ज्ञातवन्तः। वर्णविच्छेदः कथं क्रियते एतत् अपि ज्ञातवन्तः। कर्तृपदानुसारं क्रियापदस्य प्रयोगः जायते एतत् अपि ज्ञातवन्तः। क्रियापदानुसारं कर्तृपदस्य प्रयोगः अपि जायते एतत् अपि ज्ञातवन्तः। यदि क्रियापदम् एकवचने तर्हि कर्तृपदमपि एकवचने, यदि क्रियापदं बहुवचने तर्हि कर्तृपदमपि बहुवचने। अनेन प्रकारेण एव इदानीं पाठ्यपुस्तके अस्ति नु। सर्वे एव पाठ्यपुस्तकम् उद्घाटयन्तु। पश्यन्तु ध्यानेन। एषा का, एषा दोला। दोला कुत्र अस्ति? दोला उपवने अस्ति। कुत्र? अत्र एषः नूतनः शब्दः। कुत्र अर्थात् कस्मिन् स्थाने, कहाँ? उपवने अस्ति। उपवने अर्थात्
उद्याने, बगीचे में। यह क्या है? यह झूला है। झूला कहाँ है? झूला उपवन में है। एक वचन का प्रयोग था ना सब जगह। एषा का दोला अस्ति। तो ये सब प्रयोग को ध्यान से आप देखें। स्त्रीलिंग में एषा, प्रश्नवाचक क्या है उसके लिए? का। उत्तर क्या हुआ? दोला। और क्रियापद में ध्यान से देखें, अंतिम में क्या लग रहा है? ति अस्ति। फिर से पाठ्यपुस्तकस्य द्वितीयम् अनुच्छेदम्। सा का दूरार्थ है, दूर के लिए है। सा का, सा घटिका। घटिका किं सूचयति? घटिका समयं सूचयति। सूचयति अर्थात प्रकटयति, बताता है। का समयं सूचयति? घटिका समयं सूचयति। अत्र पुनः दूरार्थे सर्वनाम शब्दः कः अस्ति? सा। प्रश्नाय का। संज्ञाशब्दः कः अस्ति? घटिका। क्रियापदे किं प्रयुक्तम् अस्ति? सूचयति। अत्र अन्तिमः वर्णः, अन्तिमे ति। सा का एते सर्वनामपदे। संज्ञाशब्दः कः? घटिका। क्रियाशब्दः अस्ति क्रियापदः कः अस्ति? सूचयति। स्पष्टमस्ति नु? समीपार्थे, दूरार्थे। पुनः तृतीयम् अनुच्छेदं पश्यन्तु। बहुवचने। बहुवचने अस्ति, द्विवचने। स्त्रीलिङ्गे द्विवचने भवति ते, एते। एते के? किम् एते कोकिले? न। एते चटके। चटके किं कुरुतः? एते विहरतः। एते, ये सब के कौन है? क्या ये कोयल है? किम, क्या एते, ये दोनों कोकिले, कोयल है? दो कोयल है? न, नहीं। एते चटके, ये दोनों गौरैया हैं। चटके किम कुरुतः? दोनों गौरैया क्या कर रही हैं? किम मतलब क्या। एते विहरतः, ये दोनों फुदक रही हैं, घूम रही हैं, विहरण कर रही हैं। स्पष्ट है? तो ध्यान से देख लें। द्विवचन में हमने क्या क्या प्रयोग में किया? सर्वनाम शब्द एते के, और संज्ञा शब्द क्या था? कोकिले, चटके, और क्रियापद विहरतः, कुरुतः। स्पष्ट है? द्विवचन में क्रिया में तः और संज्ञा में अंत में ए। इदानीम कोकिला, इसके लिए हम कहते हैं क्या? एषा। और अगर कोकिले होता तो एते। किम एते विहरतः, एते किम कुरुतः, एते विहरतः। कोकिले, किम एते कोकिले, न एते न कोकिले। ये सब उत्तर इस तरह से हम कैसे दे सकते हैं? आप बातचीत में अभ्यास करेंगे। कोकिले मतलब दो कोयल, कोकिला मतलब एक कोयल, चटका एक गौरैया, चटके दो गौरैया, विहरतः घूम रही हैं, भ्रमणम कुरुतः फुदक रही हैं, दो। दो के लिए ये सब है, द्विवचन का प्रयोग। स्पष्ट है? अब फिर से दूर के लिए द्विवचन का प्रयोग। ते के। ते चालिके अस्तः। ते किं कुरुतः? ते यानं चालयतः। संज्ञा शब्द अस्ति चालिके। चालिके मतलब लेडी ड्राइवर, महिला ड्राइवर, महिला चालिका। पुनः चालयतः, चला रही हैं। किम मतलब क्या। तो ये क्या कर रही हैं? ये दोनों ये गाड़ियां चला रही हैं। फिर से अब ध्यान से देख लीजिए। द्विवचन में सर्वनाम शब्द क्या था? ते और की। संज्ञा कौन सा आया यहाँ पर? चालिके। क्रियापद कौन कौन से हैं? स्तः, कुरुतः, चालयतः। स्पष्ट है? द्विवचन में क्रियापद में क्या लगा है?
तः। संज्ञा पद में अंतिम वर्ण कौन सा हो गया? ए। अब बहुवचन नज़दीक के लिए एताः काः, एताः स्थालिकाः, किम एताः गोलाकाराः, आम एताः गोलाकाराः एव। एताः मतलब ये सब काः क्या हैं? एताः स्थालिका, ये थालियाँ हैं, बहुवचन में है। क्या ये गोलाकार हैं? हाँ, हाँ के लिए क्या है शब्द? आम। हाँ, ये गोलाकार ही हैं। यानी यहाँ सर्वनाम शब्द क्या आया? एताः काः। ये दोनों सर्वनाम शब्द है, एक प्रश्नवाचक और एक समीप के लिए। और संज्ञा शब्द क्या आया? स्थालिकाः, बहुवचन में। ध्यान से देखें, बहुवचन में अंतिम वर्ण क्या हो गया? आह। और क्रिया में ताह। क्रियापद में क्या लग रहा है? क्रियापद में अंतिम में क्या लगा? यहाँ क्रियापद है क्या? यहाँ तो क्रियापद है ही नहीं। क्रियापद में अंतिम में अंति लगता है। यहाँ आपको नहीं दिखा, आगे हम इसका प्रयोग करेंगे। एक नई चीज़ यहाँ थी, विशेष विशेषण का प्रयोग है। स्थालिकाः गोलाकाराः। ये विशेष विशेषण हमेशा एक दूसरे के समान होता है, यानी अगर विशेषण एक वचन है तो विशेष्य भी एक वचन होगा। ध्यान से देखेंगे तो वचन, विभक्ति, लिंग सब समान होना चाहिए विशेष्य और विशेषण का। जैसे चक्रम गोलाकारम अस्ति, चक्रम गोलाकारम। सूर्यः गोलाकारः, सूर्यः पुल्लिंगः अस्ति, गोलाकारः अस्ति। चन्द्रः गोलाकारः अस्ति, स्थालिकाः अपि गोलाकाराः सन्ति, स्थालिका गोलाकारा अस्ति। स्पष्टमस्ति नो? विशेष विशेषण सर्वदा एव समानं भवति। इदानीं दूरार्थे स्त्रीलिङ्गपदं बहुवचने किं भवति? ताः। ताः काः? ताः अजाः। ताः किं कुर्वन्ति? ताः चरन्ति। वे कौन हैं? वे बकरियां हैं। वे क्या कर रही हैं? वे चर रही हैं। घास खाना को कहते हैं चरना। तो यहाँ पर सर्वनाम पद क्या क्या आया बहुवचन में? ताः काः। संज्ञा पद कौन सा था? अजाः। और क्रियापद ध्यान से देखिए जो कहा था, कुर्वन्ति, चरन्ति। अंत में क्या है? अन्ति। स्पष्ट हुआ? अब एक साथ फिर से देख लीजिए, जो आपने पढ़ा पूरे को समझ लीजिए। स्त्रीलिंग सर्वनाम शब्द कौन कौन है? एषा, एते, एताः, सा, ते, ताः, का, के, काः। आकारांत स्त्रीलिंग शब्द स्पष्ट है? एक वचन, द्विवचन, बहुवचन सब समझते हैं ना? एक वचन में कोई एक शब्द बताइए। दोला। अच्छा, चटका का द्विवचन? चटके। स्थालिका का बहुवचन? स्थालिकाः। क्रियापदानि अस्ति, सूचयति, एकवचने अस्ति। कुरुतः, विहरतः, चालयतः, द्विवचने। बहुवचने कुर्वन्ति, चरन्ति। एतेषाम् अभ्यासं वयं सर्वे एव अकुर्वन्। इदानीम् अभ्यासप्रश्नान् पश्यन्तु। प्रथमं प्रश्नं पश्यन्तु। प्रथमः प्रश्नः अस्ति, उच्चारणं कुरुत। ध्यानेन सर्वेषां वर्णानाम् उच्चारणं भवेत्, ध्यातव्यमेतत्। अजा, तथैव छात्रा, लता, कलिका, प्रयोगशाला, सेविका, नौका। भवन्तः सर्वे एव कर्तुं शक्यन्ते नो? इदानीं चित्राणि दृष्ट्वा पदानि उच्चारयत। पदानि वदन्तु। सूचिका, पिपीलिका, कुञ्चिका, द्विचक्रिका, उत्पीठिका, मक्षिका,
अग्निपेटिका, अग्निपेटिका अर्थात माचिस्। इदानीं वर्णसंयोजनं कुर्वन्तु। वर्णसंयोजनं कृत्वा वदन्तु कः अस्ति पदः। कुरुतः, उद्याने, दहलन्त यहलन्त आकार द्या, नहलन्त ए ने, उद्याने। अनेन प्रकारेण एव किं किं भविष्यति? स्थालिका, घटिका, घटिका, स्त्रीलिङ्गः, मापिका, मापिका। प्रश्न संख्या 2। पदानां वर्णविच्छेदं प्रदर्शयत। अत्र पदं लिखितं वर्तते, तेषां वर्णविच्छेदनं कर्तव्यं। कोकिले, एकमेकं वर्णं पश्यन्तु। कहलन्त ओ, को, कहलन्त इ, कि, ह्रस्व इ मात्रा वर्तते। लहलन्त एकार ले, कोकिले। तथैव सर्वेषां पदानां कर्तव्यं। धहलन्त आ, धा, वहलन्त इकार वि, कहलन्त आह, काः, धाविकाः। तथैव कुञ्चिकाः। इय अत्र सर्वनाम पद अत्र स्वरवर्णः नास्ति, अतः एषः वर्णः अर्धः एव अत्र प्रयुक्तः। कहलन्त उ, इय हलन्त, चहलन्त इ, कहलन्त आ, कुञ्चिका। खट्वा, टहलन्त अस्ति नु, अतः अत्रापि स्वरवर्णः न आगमिष्यति। खहलन्त अ, टहलन्त, वहलन्त आ, खट्वा। छोरिका, स्पष्टमस्ति नु? इदानीं चित्रं दृष्ट्वा संस्कृतपदं लिखत। यदि जानन्ति, अवगच्छन्ति कः अस्ति एषः पदार्थः, वस्तु, तर्हि तेषां नामानि लिखन्तु सर्वे। उत्पीठिका, पेटिका, नौका, चटका, महिला, मापिका। प्रश्न संख्या 4। इदानीं पश्यन्तु, वचनानुसारं रिक्तस्थानानि पूरयन्ताम्। इदानीं पश्यन्तु, पूरयन्तु भवन्तः। लता, लते, लताः, तर्हि गीता, गीते, गीताः। पेटिका, पेटिके, पेटिकाः। खट्वा, खट्वे, खट्वाः। एषः सर्वनामपदः अस्ति। सा, सा, से, सा न भविष्यति। सा, ते, ताः। रोटिका, रोटिके, रोटिकाः। अग्रे गच्छामः। 5मः प्रश्नः। कोष्ठकात् उचितं शब्दं चित्वा वाक्यं पूरयत। अत्र पश्यन्तु ध्यानेन, क्रियापदे अन्तिमः कः अस्ति? वर्णः तः। अन्तिमे अस्ति प्रयुक्तं तः, अर्थात् द्विवचनमस्ति। तर्हि कस्य चयनं कर्तव्यं? द्विवचनसंज्ञाशब्दस्य चयनं कर्तव्यम्। अत्र किं भविष्यति? क इत्यस्मिन् अजे, अजे चरतः। ख अस्मिन् पश्यन्तु, क्रियापदे कः अस्ति? सन्ति, अन्ति अस्ति प्रयुक्तं। तर्हि बहुवचनस्य शब्दस्य चयनं कुर्यात्। द्विचक्रिकाः सन्ति। ग अत्र क्रियापदे किम् अस्ति? ति, चलति, अर्थात् एकवचनमस्ति नु। एकवचनस्य कः पदः अस्ति? नौका, नौका चलति। घ इत्यस्मिन् अस्ति, सूचिका अस्ति। अङ्ग इत्यस्मिन् उत्पतन्ति, बहुवचने अस्ति, अतः पदं किं भविष्यति? मक्षिकाः उत्पतन्ति। स्पष्टमस्ति नु? मक्षिके द्विवचने आसीत्, मक्षिकाः उत्पतन्ति। इदानीं सर्वनाम पदानां प्रयोगं भवन्तः एव अवगतवन्तः। इदानीं पश्यन्तु, सा, ते, ताः, एते सर्वनामपदाः सन्ति। उचितं सर्वनामपदं चित्वा रिक्तस्थानानि पूरयत। कुत्र भविष्यति सा, कुत्र भविष्यति ते, कुत्र भविष्यति ताः। यदि एकवचनं
संज्ञा एकवचने संज्ञापदः अस्ति तर्हि सा। अत्र पश्यतु, महिलाः धावन्ति, महिलाः संज्ञा अस्ति बहुवचने तर्हि किं भविष्यति? ताः। सुधा वदति, सुधा कस्मिन् वचने अस्ति? एकवचने तर्हि संज्ञा सर्वनामपद सा, सा वदति। जवनिके दोलतः, ते दोलतः। पिपीलिकाः चलन्ति, ताः चलन्ति बहुवचने शोभनं। चटके कूजतः, ते कूजतः अतिशोभनं। सर्वे इदानीम् अवगताः सन्ति। इदानीं पश्यन्तु, सप्तमः प्रश्नः। कर्तृपदं चित्वा, मञ्जूषायां कर्तृपदानि लिखितानि सन्ति। कर्तृपदं चित्वा रिक्तस्थानानि पूरयत। कर्तृपदपूर्णाय क्रियापदं ध्यानेन पश्यन्तु। तस्य अर्थः कः अस्ति, तस्य वचनं किम् अस्ति, एतत् ध्यानेन पश्यन्तु। सन्ति बहुवचने अस्ति नो? कः पदः अत्र अस्ति? सिंहाः सन्ति भवितुं शक्यते, किन्तु अन्यं पश्यन्तु, घ इत्यस्मिन् अस्ति क्रियापदं गर्जन्ति, तत्र भविष्यति नु? अतः ध्यानेन सर्वाणि वाक्यानि पश्यन्तु, ध्यानेन तत्र पूरयन्तु। प्रथमे वाक्ये किं भविष्यति? पुष्पमालाः सन्ति। पश्यति, बालकः पश्यति। लिखति, लेखिका लिखति। गर्जन्ति, के गर्जन्ति? सिंहाः गर्जन्ति। चलति, के चलन्ति? चलति द्विचक्रिका, चलन्ति द्विचक्रिका। अत्र अस्ति चलति, द्विचक्रिका चलति। सिंहाः सन्ति, पुष्पमालाः सन्ति। उभौ भवितुं शक्यते अस्म, किन्तु सिंहाः गर्जन्ति अपि भविष्यति। बालकः पश्यति, लेखिका पश्यति अपि भवितुं शक्यते। स्पष्टमस्ति नु? तथैव लेखिका लिखति, बालकः लिखति अपि भवितुं शक्यते। स्पष्टमस्ति? इदानीम् अष्टम प्रश्नं पश्यन्तु सर्वे। मञ्जूषातः कर्तृपदानुसारं क्रियापदं चित्वा रिक्तस्थानानि पूरयत। सौम्या, सौम्या किं करोति? नृत्यति। चटके किं कुरुतः? विहरतः। बालिके गायतः। छात्राः किं कुर्वन्ति? लिखन्ति। स्पष्टमस्ति? इदानीं जनाः पश्यन्ति। स्पष्टमस्ति नु? अनेन सह पाठः समाप्तः जातः इति शुभं। धन्यवादः। पुनः मिलामः।